अथ पाणिनीयसूत्रपाठे प्रथमाध्याये तृतीयः पादः। अथ पाणिनीयसूत्रपाठे प्रथमाध्याये तृतीयः पादः। अथ पाणिनीयसूत्रपाठे प्रथमाध्याये तृतीयः पादः। भूवादयो धातवः। भूवादयो धातवः। भूवादयो धातवः। उपदेशे जनुनासिक इत्। उपदेशे जनुनासिक इत्। उपदेशे जनुनासिक इत्। हलन्त्यम्। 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 न विभक्तौ तु स्माः। न विभक्तौ तु स्माः। न विभक्तौ तु स्माः। आदिर्निटुडवः। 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 शः प्रत्ययस्य। शः प्रत्ययस्य। शः प्रत्ययस्य। चुटु। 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 लशक्वतद्धिते। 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 तस्य लोपः। तस्य लोपः। तस्य लोपः। यथासङ्ख्यमनुदेशः समानाम्। यथासङ्ख्यमनुदेशः समानाम्। यथासङ्ख्यमनुदेशः समानाम्। स्वरितेनाधिकारः। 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 अनुदात्तङित आत्मनेपदम्। अनुदात्तङित आत्मनेपदम्। अनुदात्तङित आत्मनेपदम्। भावकर्मणोः। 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 कर्तरि कर्मव्यतिहारे। कर्तरि कर्म व्यतिहारे। कर्तरि कर्म व्यतिहारे। न गतिहिंसार्थेभ्यः। न गतिहिंसार्थेभ्यः। न गतिहिंसार्थेभ्यः। इतरेतरान्योन्योपपदाच्च। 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 नेर्विशः। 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 परिव्यवेभ्यः क्रियः। परिव्यवेभ्यः क्रियः। परिव्यवेभ्यः क्रियः। विपराभ्याञ्जेः। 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 आमोदो नास्य विहरणे। आमोदो नास्य विहरणे। आमोदो नास्य विहरणे।